धन्यवाद स्वागत कृपया लेखनी स्वीकरोतु ददातु धन्यवाद स्वीकरोतु धन्यवाद स्वागत इतोपि ददा कृपया पत्रं स्वीकरोतु ददातु एतत् पठितवन्तः पुनः यथा गच्छामि अहं विद्यालयं गच्छामि अहं गृहं गच्छामि अहं पुस्तकालयं गच्छामि अहं कार्यालयं गच्छामि अहं भोजनालयं गच्छामि अहं वाचनालयं गच्छामि अहं कार्यालयं गच्छामि अहं औषधालयं गच्छामि अहं महाविद्यालयं गच्छामि अहं विश्वविद्यालयं गच्छामि स्पष्टम् इदानीम् अहं रुड़कीं गच्छामि अहं हरिद्वारं गच्छामि अहं ऋषिकेशं गच्छामि अहं देहलीं गच्छामि अहं अयोध्यां गच्छामि स्पष्टम् एकमेकं वाक्यं वक्तुं शक्नोति अहं विद्यालयं गच्छामि बहु शुभम् इतोपि अहं पुस्तकं पठामि पुस्तकं पठामि शुभम् इतोपि अहं उद्यानं गच्छामि उत्तमम् अहं मन्दिरं गच्छामि मन्दिरं गच्छामि पृष्ठे अहं क्रीडालयं गच्छामि क्रीडालयं गच्छामि अहं दुग्धं पिबामि अहं दुग्धं पिबामि अहं चषकं नयामि महोदय अहं मन्दिरं गच्छामि मन्दिरं गच्छामि पुस्तकालयं गच्छामि अहं कक्षायां कक्षां गच्छामि महोदय मध्ये अहं देवालयं गच्छामि देवालयं गच्छामि अत्र पृष्ठे अहं पुस्तकं पठामि भवति अहं कार्यालयं गच्छामि महोदय अहं वनं गच्छामि वनं गच्छामि अहं राजेन्द्रभवनं गच्छामि राजेन्द्रभवनं गच्छामि स्पष्टं तदेव पठामि अहं रामायणं पठामि शिशुपालवधं पठामि महाभारतं पठामि रघुवंशमहाकाव्यं पठामि राजनीतिशास्त्रं पठामि अथवा भौतिकशास्त्रं पठामि समीचीनं वक्तुं शक्नोति एकमेकं वाक्यं शीघ्रं शीघ्रम् अग्रे चलामः अहं संस्कृतं वदामि बहु शोभनम् अहं जयशङ्करप्रसादस्य कामायनीं पठामि बहु शोभनम् इतोपि अहं पत्रं पठामि गणितशास्त्रं पठामि संस्कृतभाषायाः अध्ययनं करोमि पृष्ठे अहं शोधपत्रं पठामि शोधपत्रं पठामि अहं सायंकाले संस्कृतभाषणं शिबिरं गच्छामि संस्कृतभाषायाः शिबिरं गच्छामि फलं खादामि इतोपि अहम् आपणं गच्छामि बहु शोभनम् अहं भवतः छायाचित्रं पश्यामि अहं भवतः छायाचित्रं पश्यामि स्पष्टं गच्छामि खादामि पिबामि नयामि वदामि उत्तिष्ठामि उपविशामि समीचीनं यानि अग्रे पुरतः पृष्ठतः वामतः दक्षिणतः उपरि उपरि अधः अधः पुरतः पुरतः पृष्ठतः पृष्ठतः वामतः वामतः दक्षिणतः दक्षिणतः उपरि उपरि अधः अधः पुरतः पुरतः पृष्ठतः पृष्ठतः वामतः वामतः दक्षिणतः दक्षिणतः उपरि उपरि अधः अधः स्पष्टम् यानि मम पुरतः चित्रं
मम पुरतः शिक्षकम् अस्ति मम शिक्षकः छात्रा अस्ति मम बालकः बालकः अस्ति मम दक्षिणतः बालकः अस्ति मम उपरि छात्री अस्ति मम पृष्ठे महोदय उत्तमम् इतोपि अत्र उत्थाय अहं सहायतां करोमि पुरतः मम पुरतः शिक्षकः अस्ति बोधोग्रं हा इतोपि अत्र लोकहितं
क्रियापद पुष्पं सर्वे प्राप्तवन्तः एतत् कृष्णम् अस्ति अत्र पश्यन्तु प्रथमपङ्क्तौ अस्ति गच्छति पठति पतति अस्ति अहम् एकवचनं वदामि भवन्तः बहुवचनं वदिष्यन्ति यथा गच्छति गच्छति समीचीनम् गच्छति गच्छति पठति पठति पतति पतति क्रीडति क्रीडति वदति वदति पिबति पिबति लिखति लिखति नयति नयति पश्यति पश्यति भवति भवति मिलति मिलति त्यजति त्यजति खादति खादति जानाति जानाति जानन्ति करोति करोति कुर्वन्ति करोति कुर्वन्ति कुर्वन्ति शृणोति शृणोति शृण्वन्ति ददाति ददाति ददति ददाति ददति ददति भिन्नमस्ति चेत् प्रेषयति प्रेषयति प्रेषयन्ति प्रक्षालयति प्रक्षालयन्ति स्थापयति स्थापयन्ति उत्तिष्ठति उत्तिष्ठन्ति उपविशति उपविशन्ति स्मरति स्मरन्ति आगच्छति आगच्छन्ति स्वीकरोति स्वीकरोति स्वीकुर्वन्ति आनयति आनयन्ति अस्ति सन्ति सन्ति गृह्णाति गृह्णन्ति गृह्णन्ति गृह्णाति गृह्णन्ति क्रीणाति क्रीणन्ति सूचयति सूचयन्ति पुनः रोदिति रोदन्ति रुदन्ति रोदिति रुदन्ति रुदन्ति निन्दति निन्दन्ति निन्दन्ति इच्छति इच्छन्ति शक्नोति शक्नोति शक्नुवन्ति शक्नुवन्ति शक्नोति शक्नुवन्ति आह्वयति आह्वयन्ति आह्वयन्ति स्पष्टम् इदानीं किं से परिवर्तनं कुर्मः अहं वदामि बालकः गच्छति भवन्तः किं वदिष्यन्ति बालकः गच्छति बालकः पठति बालकः पठन्ति बालकः पतति बालकः पतन्ति बालकः क्रीडति बालकः क्रीडन्ति बालकः वदति बालकः वदन्ति बालकः पिबति बालकः पिबन्ति बालकः लिखति बालकः लिखन्ति बालकः नयति बालकः नयन्ति बालकः पश्यति बालकः पश्यन्ति बालकः भवति बालकः भवन्ति बालकः मिलति बालकः मिलन्ति बालकः त्यजति बालकः त्यजन्ति बालकः खादति बालकः खादन्ति बालकः जानाति बालकः जानन्ति बालकः करोति बालकः कुर्वन्ति बालकः शृणोति बालकः शृणोति बालकः ददाति बालकः ददाति ददति बालकः प्रेषयति बालकः प्रेषयन्ति बालकः प्रक्षालयति बालकः प्रक्षालयन्ति बालकः स्थापयति बालकः स्थापयन्ति बालकः उत्तिष्ठति बालकः उत्तिष्ठन्ति बालकः उपविशति बालकः उपविशन्ति बालकः स्मरति बालकः स्मरन्ति अस्तु तत् पर्याप्तमस्ति अन्यत् स्वयमेव कुर्वन्तु समीचीनम् इदानीम् अग्रे पठामि किञ्चित् महोदय आगच्छतु तत्र पश्यन्तु ध्यानेन महोदय अस्ति महोदयः अत्र इदानीम् इतः महोदयः गच्छति कः गच्छति बहु सुवर्णं महोदयः इतः महोदयः इतः तत्र गच्छति महोदयः कुतः तत्र गच्छति महोदयः कुतः तत्र गच्छति महोदयः
महोदयः इतः तत्र गच्छति महोदयः कुतः तत्र गच्छति इतः तत्र गच्छति स्पष्टं हां महोदयः ततः अत्र आगच्छति महोदयः ततः अत्र आगच्छति महोदयः कुतः अत्र आगच्छति ततः अत्र आगच्छति इतः तत्र गच्छति स्पष्टं इदानीं वाक्यानि वक्तुं शक्नुवन्ति यथा अहम् इतः गृहं गच्छामि अहम् इतः रुड्कीनगरं गच्छामि अहम् इतः IIT मुख्यद्वारं गच्छामि अहम् इतः अन्य विभागं गच्छामि अहम् इतः भोजनालयं गच्छामि अहम् इतः आपणं गच्छामि स्पष्टम् अभवत् वाक्यानि वक्तुं शक्नुवन्ति शीघ्रं शीघ्रं कृपया भवान् ततः अत्र आगच्छतु बहु सुवर् तथा सम्यक् तस्मिन् अभ्यासं कुर्मः अहम् इतः खेलपरिसरे गच्छामि खेलपरिसरं गच्छामि बहु सुवर्णं इतोपि शीघ्रं शीघ्रं वदन्तु इतः गृहं गच्छामि भवती वदतु इतः बहिः गच्छामि बहु सुवर्णं अहम् इतः उपविशामि इतः तत्र उपविशामि भवति अहम् इतः प्रयोगशालायां गच्छामि प्रयोगशालां गच्छामि अहम् इतः गृहं गच्छामि इतः गृहं गच्छामि इतः भवनं अहम् इतः छात्रावासं गच्छामि अहम् इतः पठामि इतः संस्कृतपठनाय गच्छामि इतः भवनं गच्छामि शताब्दीद्वारं गच्छामि भवनं गच्छामि संस्कृतगृहं सस्यान्ते देहली देहरादून धूमशकटयानं दिल्लीतः देहरादून गच्छति दिल्लीतः देहरादूनं गच्छति इदानीम् इतः ततः मुख्यद्वारं च गच्छामि स्पष्टम् अभवत् इतः तत्र इतः रुड्कीनगरं पुनः अहम् इतः द्वारं गच्छामि अथवा विभागस्य मुख्यद्वारं गच्छामि ततः IIT मुख्यद्वारं गच्छामि ततः बस् स्थानकं गच्छामि ततः रामनगरं गच्छामि स्पष्टं भवति न वा भवति इदानीम् एक एतत् पश्यामः यथा महोदय पश्यन्ति सर्वे पश्यन्ति अत्र किञ्चित् हस्ते इदमस्ति अतः यत्र न गच्छन्ति तत्र वदन्तु वा सर्वप्रथं रुड्कीनगरं बालकः इतः रुड्कीनगरं गच्छति बालकः कुतः रुड्कीनगरं गच्छति बहु सुवर्णं ततः हरिद्वारं गच्छति ततः कुत्र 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 आगच्छति स्पष्टं यथा रुड्कीनगरम् इदानीं रुड्कीनगरतः रुड्कीनगरं रुड्कीनगरतः
बालकः रुड़की नगरतः हरिद्वारं गच्छति। बालकः कुतः हरिद्वारं गच्छति? हरिद्वारं गच्छति। बालकः हरिद्वारतः कुत्र गच्छति? बालकः देहरादूनतः कुत्र गच्छति? बालकः केदारनाथतः कुत्र गच्छति? बालकः बद्रीनाथतः कुत्र गच्छति? बालकः ऋषिकेशतः कुत्र गच्छति? बालकः गुरुकुलतः कुत्र आगच्छति? विद्यालयः कार्यालयः पुस्तकालयः औषधालयः भोजनालयः कार्यालयः स्त्रीलिङ्ग शब्दः यथा किमस्ति वाटिका वाटिका तः वाटिका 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 तः वाटिका वाटिका तः पाठशाला यज्ञशाला यज्ञशाला तः भोजनशाला भोजनशाला तः प्रयोगशाला प्रयोगशाला तः समीचीनम्। इदानीं पुनः नपुंसकलिङ्गे नगरं नगरं नगरतः नगरं नगरतः भवनं भवनतः मन्दिरं मन्दिरतः समीचीनम्। इदानीं वाक्यानि वक्तुं शक्नुवन्ति एकमेकं वाक्यं स्पष्टम् अवत् न वा अवत् सर्वत्र तः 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 प्रयोगशालातः प्रयोगशाला मन्दिरे किं भिन्नमस्ति भिन्नं किमपि नास्ति प्रयोगशालात् न भवति प्रयोगशालायाः भवति स्त्रीलिङ्ग शब्दमस्ति परन्तु तत्र पञ्चमी विभक्ति अस्ति अत्र तस्य प्रत्ययः अस्ति द्वयोः प्रयोगः एकस्मिन् एव अर्थे भवति तद् एवमस्ति तथा इदानीम् अहं पाठितवान् कार्यालयतः पाठशालातः भवनतः परञ्च भिन्नं भवति कार्यालयात् पाठशालायाः भवनात् विभक्ति मध्ये सर्वत्र भिन्नं भवति तस्य प्रत्ययस्य योजनेन तः यदि योजयामः सर्वत्र योजितुं शक्नुमः स्त्रीलिङ्ग शब्दं भवेत् पुल्लिङ्गं भवेत् नपुंसकलिङ्गं च भवेत् तेन सरलं भवति प्राथमिकस्तरे अनन्तरं वयं पठितुं शक्नुमः वक्तुं शक्नुमः सा वदन्ति इदानीं वाक्यानि अहं पुस्तकालयः पुस्तकालयतः अत्र गच्छामि अत्र आगच्छामि बहु सम्यक् अत्र गच्छामि इतोपि अहं सायङ्काले कक्षातः इतः आगच्छामि कक्षातः अत्र आगच्छामि इतोपि वाक्यानि वदन्ति वा अहम् इतः भोजनालयं गच्छामि इतः भोजनालयं गच्छामि अहं रुड़कीनगरतः हरिद्वारं गच्छामि रुड़कीनगरतः हरिद्वारं गच्छामि अहं संस्कृतकक्षा द्वारं गच्छामि संस्कृतकक्षातः विभागं गच्छामि बहु सुवर्णम् अहं वाटिकातः गृहं गच्छामि पृष्ठे सत्रात् अहं रुड़कीनगरं गृहं गच्छामि सत्रतः अथवा सत्रात् बहु सुवर्णं इतोपि महोदय मध्ये वदन्तु वा अहं हरिद्वारनगरतः अत्र आगच्छामि बहु सुवर्णम् अत्र आगच्छामि भवती अहं कक्षातः गृहं गच्छामि
बहु सुंदरम अहम भोजन शालातः भवनं गच्छामि हां भोजन कौन अस्तु सुंदरम अहम कक्षातः शताब्दी वारं गच्छामि हां शताब्दी वारं गच्छामि अहम पुस्तकालयातः कक्षायां गच्छामि कक्षायां अतो कक्षां गच्छामि बहु सुंदरम हां वदतु वा अहम प्रातः काले भवन्तः पुस्तकालयं गच्छामि एकवारं एतत् पत्रकम् अपि पश्यन्तु पुनः अभ्यासं कुर्वन्तु इदानीं तदेव अस्ति गृहं सर्वप्रथमं गृहं बालकः एव सरलं बालकः गृहतः वाटिकां गच्छति बालकः कुतः वाटिकां गच्छति वाटिकातः कुत्र गच्छति देवालयतः कुत्र गच्छति बालकः शालातः कुत्र गच्छति वित्तकोशं वित्तकोशं तत्र धनं भवति ददाति निष्कास्यति वित्तकोशतः कुत्र गच्छति बालकः कार्यालयतः कुत्र गच्छति बालकः आपणतः कुत्र गच्छति बालकः उपहारगृहतः कुत्र गच्छति आपणं यत्र वस्तूनि भवन्ति उपाहारं यत्र वयं स्वल्प आहारं कुर्मः अल्पाहारं समोसा चौमिन् इत्यादि वित्तकोशः इतोपि एतत् स्पष्टम् अभवत् अग्रे चलामः अग्रे वाक्यानि वदन्ति वा शीघ्रं शीघ्रं एकं वाक्यं वदति आपणतः मिष्टान्नम् आनयामि अहं विद्यालयतः गृहं गच्छामि हा विद्यालयतः गृहं गच्छामि अहं प्रकोष्ठतः मुख्यद्वारं गच्छामि हा बहु सुन्दरं अहम् इदानीं कक्षातः गच्छामि हा कक्षातः गच्छामि अत्र अत्रतः तत्र गच्छति इतः इतः अत्रतः इतः गृहं गच्छामि पुस्तकालयं गच्छामि पर्याप्तम् इदानीं यथा इदानीम् अस्ति अत्र समीचीनं परन्तु गमनस्मि इतः अत्र इतः अत्र मत्र इत्युक्ते इतः इत्युक्ते यहाँ से समीचीनम् अत्र इत्युक्ते यहाँ इतः इत्युक्ते यहाँ से समीचीनम् तत्र इत्युक्ते वहाँ ततः वहाँ से स्पष्टम् अस्तु इदानीं महोदय भवतः नाम किं हरि भवतः नाम किं मम नाम शिखर बहु सुन्दरं भवतः जनपदस्य नाम किं
नगरस्य नाम किम् रुड़की नगर मौसम भवतः राज्यस्य नाम किम् मम राज्यस्य नाम मध्यप्रदेशः अस्ति मध्यप्रदेशः अस्ति भवत्याः महाविद्यालयस्य नाम किम् मम महाविद्यालयस्य नाम IIT रुड़की अस्ति भवतः देशस्य नाम किम् अस्ति मम देशस्य नाम भारत अस्ति भारत अस्ति भवतः देशस्य नाम किम् अस्ति मम गृहस्य नाम नास्ति बहु शोभनम् भवतः पुस्तकस्य नाम किम् अस्ति मम पुस्तकस्य नाम भौतिकशास्त्रम् मम पुस्तकस्य नाम भौतिकशास्त्रम् अस्ति एषः विभागः अस्ति एतस्य विभागस्य नाम किम् अस्ति एतस्य विभागस्य नाम प्रबन्धकविभागः अस्ति ज्ञातवन्तः किम् समीचीनम् इदानीं भवन्तः प्रश्नं पृच्छन्ति यथा भवतः नाम किम् अस्ति भवतः पितुः नाम किम् अस्ति भवतः जनन्याः नाम किम् अस्ति भवतः गृहस्य नाम किम् अस्ति भवतः जनपदस्य नाम किम् अस्ति वयं प्रश्नान् पृच्छामः तदा एतस्य आवश्यकता भवति इदानीं पृच्छन्ति मम नाम विष्णुः अस्ति मम गृहस्य नाम विष्णुभवनम् अस्ति भवान् विद्यालयः भवतः विद्यालयस्य नाम मम विद्यालयस्य नाम दिल्ली पब्लिक् स्कूल् अस्ति अहं तु वदामि इतोपि भवान् अत्र आगच्छति अहं गृहतः अत्र आगच्छामि बहु शोभनम् इतोपि शीघ्रं शीघ्रं भवान् गृहं कुत्र अस्ति मम गृहं रुड़कीनगरे अस्ति किम् इदानीं किं भवता उपरि किम् अस्ति मम उपरि छदि अस्ति बहु शोभनं मम जन्मदिनाङ्कः स्वतन्त्रदिवसः यदा भवति स्वतन्त्रदिवसः अस्ति मम अधः कुट्टिमः अस्ति बहु शोभनं भवतः जन्मदिवसः कदा भवति मम जन्मदिवसः स्वतन्त्रदिवसे भवति 15 अगस्त् इत्युक्ते मम जनन्याः नाम श्रीमती सुशीलादेवी अस्ति बहु शोभनं भवतः किं भाषा वदति अहं संस्कृतभाषां वदामि इतोपि भवती वदन्तु न भवती भवतः किं वर्णं वस्त्रं रोचते रोचते मह्यं नीलवर्णं रोचते भवान् किमर्थं जीवनं करोति अहं संस्कृताय जीवनं करोमि प्रातःकाले अल्पाहारं खादामि समीचीनं यदि स्पष्टं वा किं यथा पुनः सुनीलमहोदयः इतः कार्यालयं गच्छति सुनीलमहोदयः इतः कुत्र गच्छति सुनीलमहोदयः कार्यालयतः भोजनालयं गच्छति सुनीलमहोदयः कार्यालयतः कुत्र गच्छति स्पष्टम् अहम् इतः स्वप्रकोष्ठं गच्छामि भवान् इतः कुत्र गच्छति अहम् इतः आसारभवनं गच्छति
आजाद भवन गच्छामि इतः कुत्र गच्छति बहिः गच्छामि भवान् इतः कुत्र गच्छति अहम् अत्र गच्छामि हा भवान् कुत्र गच्छति अहम् इतः पटले भवनं गच्छामि हा पटले भवनं गच्छामि हा भवान् कुत्र गच्छति मंदिर प्रांगणे गच्छामि स्पष्टं कुत्र इदानीं भवन्तः प्रश्न पृच्छन्तु अहम् उत्तरं ददामि कुत्र अहम् इतः गृहं गच्छामि इतोपि प्रश्नं पृच्छन्तु मम पितामहः नाम श्री धर्मानन्दः अस्ति कुत्र इदानीं कुत्र भवान् कुतः अहं रुड्कीनगरतः आगच्छामि कुत्र इदानीं भवान् कुत्र निवसति भवान् कुत्र पठति कुत्र लिखति कुत्र खादति कुत्र इत्युक्ते मम जन्मस्थानं रुद्रप्रयाग जनपदे अस्ति गौशोभनम् भवान् ततः किं किं पश्यन्ति अहम् इतः सर्वान् पश्यामि शोभनम् इतोपि भवतां किं भाषा रोचयति मां संस्कृतभाषां रोचयति समीचीनं हा इतोपि भवान् कदा लिखति अहं प्रातः कार्ये लिखामि अस्तु इदानीं वदन्तु किं पुत्र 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 कति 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 कदा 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 कुतः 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 कथं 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 किमर्थं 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 किं किं पुत्र पुत्र कति कति कदा कदा कुतः कुतः कथं कथं किमर्थं किमर्थं किं किं पुत्र पुत्र कति कति कदा कदा कुतः कुतः कथं कथं किमर्थं किमर्थं किं किं पुत्र पुत्र कति कति कदा कदा कुतः कुतः कथं कथं किमर्थं किमर्थं अर्थं स्पष्टं वद किं पुत्र कुतः इत्युक्ते अहं रुड्कीनगरतः अत्र आगच्छामि सुनीलमहोदयः कार्यालयतः अत्र आगच्छति सुनीलमहोदयः कुतः अत्र आगच्छति सुनीलमहोदयः हरिद्वारतः अत्र आगच्छति सुनीलमहोदयः कुतः अत्र आगच्छति सुनीलमहोदयः देहरादूनतः अत्र आगच्छति सुनील महोदय कुतः अत्र आगच्छति स्पष्टं कुतः हा भवान् कुतः अत्र आगच्छति भवान् कुतः अत्र आगच्छति सोहरम् अहं विद्यालयतः अत्र आगच्छति अत्र आगच्छामि हा महोदय भवान् कुतः अत्र आगच्छति किं पुत्र कति कदा कुतः कथं किमर्थं यथा इदानीम् अहं वदामि यथा एकं द्वे त्रीणि चत्वारि पञ्च कति अङ्गुल्यः सन्ति कति अङ्गुल्यः सन्ति इदानीम् एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव कति व्यजनानि सन्ति नव व्यजनानि सन्ति समीचीनम् इदानीम् इत्युक्ते चत्वारिंशत् चत्वारिंशत् आसन्दाः
सन्ति कति आसन्दाः सन्ति चत्वारिंशत् सन्ति हां यानी असीति असीति छात्राः सन्ति कति छात्राः सन्ति असीति छात्राः सन्ति हां बहु शुभम् अत्र पत्रकम् अस्ति एकं द्वे त्रीणि चत्वारि पञ्च षड् सप्त कति पत्रकाणि सन्ति सप्त पत्रकाणि सन्ति इदानीं वस्तूनि एकं द्वे त्रीणि चत्वारि पञ्च षड् सप्त अष्ट नव कति वस्तूनि सन्ति नव वस्तूनि सन्ति स्पष्टम् भवतः पार्श्वे कति लेखन्यः सन्ति मम पार्श्वे एकं लेखनी अस्ति एका लेखनी अस्ति भवतः पार्श्वे कति रूप्यकाणि सन्ति मम पार्श्वे रूप्यकाणि नास्ति भवतः पार्श्वे चत्वारि नयनम् अस्ति भवतः पार्श्वे कति टिप्पणीपुस्तिकाः सन्ति मम पार्श्वे पञ्चपुस्तकानि सन्ति पञ्चपुस्तकानि सन्ति भवतः पार्श्वे कति पत्रकाणि सन्ति समीचीनं किं पुत्र कति कदा स्पष्टम् अभवत् पुनः कुतः पुनः कथं कथं यथा यथा पत्रकमस्ति स्पष्टं पत्रकं कथमस्ति पत्रकं सम्यक् अस्ति सम्यक् अस्ति उत्तमम् अस्ति पत्रकं सम्यक् अस्ति चित्रं कथम् अस्ति सम्यक् अस्ति चित्रं सम्यक् अस्ति बहु शोभनम् तालः कथम् अस्ति तालः सम्यक् नास्ति बहु शोभनम् गोलदीपः कथम् अस्ति गोलदीपः सम्यक् नास्ति बहु शोभनम् पत्रकं कथम् अस्ति पत्रकं सम्यक् अस्ति सिक्तवर्तिका कथम् अस्ति सम्यक् नास्ति वर्णलेखनी कथम् अस्ति स्पष्टम् अभवत् यथा भवतः स्वास्थ्यं कथम् अस्ति सम्यक् अस्ति भवतः महाविद्यालयः कथम् अस्ति मम महाविद्यालयः सम्यक् अस्ति भवत्याः नगरं कथमस्ति सम्यक् अस्ति अथवा उत्तमम् अस्ति समीचीनम् भवत्याः भवतः भवनं कथमस्ति कथमस्ति सम्यक् अस्ति यथा इदानीं बोधित्वा न चित्रं कथम् अस्ति सम्यक् अस्ति समीचीनं सान्द्रमुद्रिका कथम् अस्ति सम्यक् नास्ति समीचीनम् इदानीं भवन्तः प्रश्नं पृच्छन्तु मम स्वास्थ्यं सम्यक् अस्ति मम वस्त्रं सम्यक् अस्ति भवतः वस्त्रं कथमस्ति मम सम्यक् अस्ति मम लेखनी सम्यक् अस्ति उत्तमम् अस्ति इतोपि सम्यक् विलोमं किमस्ति असम्यक् सम्यक् नास्ति प्रश्नं पृच्छन्तु अग्रे गच्छामि बेङ्क् मध्ये अहं न दृष्टवान् अतः अहं न जानामि
महोदयः भोजनार्थं भोजनालयं गच्छति। महोदयः किमर्थं भोजनालयं गच्छति? स्पष्टं वा? इदानीं भवन्तः प्रश्नं पृच्छन्तु, किमर्थं संस्कृत पठनार्थम् अत्र आगच्छामि। भवन्तः किमर्थं भोजनं गृह्णन्ति? अहं जीवनयापनार्थं भोजनं करोमि। संस्कृतं किमर्थं पठति? अहं संस्कृतेः रक्षणाय संस्कृतं पठामि, अथवा रक्षणार्थं। भवतः किमर्थं मुखं प्रक्षालयति? मुखं मलिनं भवति, अतः स्वच्छकरणार्थं मुखं प्रक्षालयामि। अत्र महोदय किमर्थं मन्दिरं गच्छति? मन्दिरं महोदयः पूजनार्थं मन्दिरं गच्छति। महोदय पठनार्थं पुस्तकालयं गच्छति। अहम् ईश्वरस्य अनुग्रहार्थं पूजां करोमि। किमर्थं वदति? अहं पाठनार्थं वदामि, बोधनार्थं वदामि। भवतः भोजनार्थं कुत्र गच्छति? अहं भोजनार्थं भोजनालयं गच्छामि। महोदय अत्र भवतः नास्ति, भवान् एकमपि भवान् किमर्थं वोट् ददति? अहं देशस्य रक्षणार्थम् अथवा देशस्य विकासार्थं वोट् ददामि। बहु सुवर्णं। भवता किमर्थं चलचित्रं पश्यति? चलचित्रम् अहं मनोरञ्जनार्थम् अथवा शिक्षाग्रहणार्थं चलचित्रं पश्यामि। प्रातःकाले कुक्कुटः किमर्थं वदति? प्रातःकाले कुक्कुटः जनानां जागरणार्थं वदति। अहं भ्रमणार्थं उद्यानं गच्छामि। भवान् इत्युक्ते अभवत् इत्युक्ते आपका, भवतः नाम किम् अस्ति? आपका नाम किम् अस्ति? भवान् इत्युक्ते आप्, जनाः कुक्कुरं किमर्थं पालयन्ति? जनाः स्वकीयरक्षणार्थं कुक्कुरं पालयन्ति। किमर्थं पीडयन्ति? अहं शरीरस्य स्वास्थ्यरक्षणार्थं क्रीडामि। भवतः दिनचर्या कथम् अस्ति? मम दिनचर्या बहु व्यस्ता अस्ति। पृष्ठे ये सन्ति ते वदन्ति, भवन्तः पृष्ठे किमर्थं चिकित्सालयं गच्छति? महोदय औषधार्थं चिकित्सालयं गच्छति। भवान् किं लाभार्थे प्रातःकाले भोजनं करोति? अहं स्वास्थ्यलाभार्थं प्रातःकाले भोजनं करोमि। स्पष्टम्? एकवारम् उच्चारणं कुर्मः। किं? कुत्र? कति? कदा? कुतः? कथं? किमर्थं? किं? कुत्र? कति? कदा? कुतः? कोऽपि वक्तुं शक्नोति? किं कोऽपि बोल सकता अस्ति? किं कुत्र कति कदा? किं
पुत्र पुत्र पति पति पदा पदा पुत्र पुत्र कथम किमर्थम सुनील महोदय आगच्छति सुनील महोदय आगच्छति पत्रकम् अपि आनयति पत्रकम् अपि आनयति किं कुत्र कति कदा स्पष्टम् अभवत् समस्या अस्ति कापि नास्ति अस्तु एकवारं स्मरणं कुर्मः किं कुत्र कति कदा समयः अस्ति किस किस को याद अभवत् किस किस को याद अभवत् किं कुत्र कति कदा याद अभवत् अस्तु एकवारं वदामः मिलित्वा सम्यक् किम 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 हस्ते गणना कृत्वा अपि किम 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 पुत्र पुत्र पति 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 कदा कदा किम किम पुत्र पुत्र पति पति कदा कदा कुतः कुतः कथम कथम किमर्थम किमर्थम कुतः कुतः कथम कथम किमर्थम किमर्थम किम किम पुत्र पुत्र पति पति कदा कदा कुतः कुतः कथम कथम किमर्थम किमर्थम इदानीं अधरं पश्यामः सम्यक् पत्रकेन पश्यामः इदानीं किम पुत्र कति कदा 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 कुतः कथम किमर्थम कुतः कथम किमर्थम किम पुत्र कति कदा किम पुत्र कति कदा यदि वदामः किम पुत्र कति कदा किम पुत्र कति कदा किम पुत्र कति कदा किम पुत्र कति कदा
आपका जो संस्कृत जो भी सबसे लवर होते हैं बेटा जो है दो तीन बार बताने के बाद उसने सीख लिया और उसका गीत हमने रिकॉर्ड किया कि स्टेशन फिनलैंड अभी यूरोप में जो है ये संस्कृत का सब खूब चल रही है। शायद हम ऐसे कर सकते हैं कि हमारा जन्मदिन जब भी होगा आज हमारे पाँच छः दिनों में पार्टिसिपेंट्स में किसी का जन्मदिन आएगा कैन वी सिंग टुगेदर। सबसे पहले आपका जन्मदिन चाहता हूँ मुझे किसका आ रहा है आज कल फिर मंगल बुध एकविंशति मम जन्मदिनम एकविंशति दिनांके भविष्यति सब लोग मिलके एक व्यक्ति हुए अब बहुत सारे नाम व्यक्ति स्वप्न एक बार हम सबका मिलित हुआ अभी एक हम बता दें सात पंचवाद में समस्या
सार्धपञ्चवादने मेलिष्यामः जिसको भी संस्कृत में कि यह कोपि समस्या अस्ति कृपया हस्तम ऊपर करो यह कोपि जिसको भी समस्या है 5:30 को आने निश्चयेन भवान् गृहे आगच्छतु सार्धपञ्चवादने श्वः कक्षा भविष्यति अस्तु Thank you.